Govinda. धीराः परिधानं इदोनिं मरीचीनां पदमिच्छन्ति देवसः। यो देवेभ्य आतपति यो देवानां पुरोहितः। ऊर्ध्वो यो देवेभ्यो जातः। नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः। देवा अग्रे दधब्रुवन्। यस्यैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे। ईश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनौ व्यात्तम्। इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा। सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भुवं विश्वनारायणं देवमक्षरं परमं प्रभुं विश्वधं नारायणं महाज्ञेयं विश्वात्मानं परायणं। नारायणपरं ब्रह्म तत्त्वन्नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। यच्च किञ्चित् जगत्यस्मिन् दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अनन्तमव्ययं कविगुं समुद्रें तं विश्वसम्भुवं पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम्। अधोनिष्ठाभिदस्यां नाभ्यामुपरि तिष्ठति। हृदयं तद्विजानीयात् विश्वस्यायतनं महत्। सन्ततगुं शिराभिस्तुलं भक्त्या कोशसन्निभं तस्यां ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं। तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः। नीलतो यदमध्यस्थाद्विद्युल्लेखेव भास्वरा।